ॐ श्री संकटनाशन हनुमान अष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करस्यत्युयं मम। ॐ हनुमान्यञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं। यया जीवतवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजयस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञात्वान् जानकी स्वयं। रावणतः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ती विमोचन महाभुज। कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठे श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं। ग्रहभूतार्तिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्। त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करस्यत्युयं मम। ॐ हनुमान्यञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं। यया जीवतवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजयस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञात्वान् जानकी स्वयं। रावणतः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ती विमोचन महाभुज। कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठे श्रद्धयान्वितः
सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्तिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात् त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणम् धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करस्यत्युयं मम। ॐ हनुमान्यञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतम् यया जीवतवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजयस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञात्वान् जानकी स्वयं रावणतः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ती विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठे श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्तिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात् त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणम् धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करस्यत्युयं मम। ॐ हनुमान्यञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतम् यया जीवतवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजयस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञात्वान् जानकी स्वयं रावणतः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु
रुद्रावतारभक्तार्ती विमोचनमहाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्तिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात् त्रिवारं पठेनाच्छीघ्रं नरो मुच्येत सङ्कटात्।